नमो मित्राणि एन्ट्रियार् ब्लागर्स् प्रति स्वागतम्। एतत् किं मिनी ब्लाग् इत्युक्ते अद्य एकं वयं चित्रं द्रष्टुं गमिष्यामः। तद् मिनी ब्लाग् एव। किं चित्रम् इत्युक्ते अस्माकं राष्ट्रीय स्वयंसेवक संघस्य शताब्दम् अधिकृत्य हिंदी भाषया शतक इति नाम्नि एकं चित्रम् आगतमस्ति। तदेव वयं द्रक्ष्यामः। इदानीं वयं गृहात् प्रस्थानं कुर्मः। चलचित्रशालां प्राप्तवन्तः। चित्रं द्रष्टुं गच्छामः। राष्ट्रीय स्वयंसेवक संघ। पर संघ के अधिकारियों से मेरी अपेक्षाएं बड़ी है। अध्यात्म की चाह मुझे भी है माधवराव। एतत् चित्रं सपादद्विघण्टात्मकम् अस्ति। अस्य चित्रस्य वैशिष्ट्यम् अस्ति एतत् सम्पूर्णं चित्रमपि आर्टिफिशियल् इंटेलिजेंस उपयुज्य कृतम्। एतत् चित्रं यद्यपि हिंदी भाषया कृतं तथापि वयं सरलतया अवगन्तुं शक्नुमः। एतत् चित्रम् अहम् आस्वाद्य दृष्ट्वा गृहं च प्रत्यागतवान्। मित्राणि, इदानीं वयं शतक चित्रं दृष्ट्वा गृहं प्रत्यागतवन्तः। चित्रस्य विषये एकपदेन वक्तव्यम् इत्युक्ते बहु उत्तमम्। अन्यत् किमपि वक्तव्यं नास्ति। तावत् सुन्दरतया ते चित्रीकरणं कृतवन्तः। बहु उत्तमतया एतत् शतक चित्रम् आसीत्। अस्य चित्रस्य विशेषः एकः अस्ति। कः इत्युक्ते एतत् चित्रं सम्पूर्णतया आर्टिफिशियल् इंटेलिजेंस AI उपयुज्य एव कृतम् अस्ति। अत्र चित्रे ये भवन्ति ते सर्वे वास्तविकाः न, सर्वे AI उपयुज्य आगताः एव। वयं सर्वे जानीमः आर्टिफिशियल् इंटेलिजेंस उपयुज्य वयं वीडियोस् कुर्मः चेत् बहुत्र दोषाः भवन्ति, परन्तु एतस्मिन् चित्रे अहम् एकत्रापि दोषं न दृष्टवान्। अत्र युद्धस्य सीन्स् अपि आसन्, परन्तु तदपि बहु वास्तविकतया बहु सुन्दरतया आसीत्, यथापि AI उपयुक्तम्। अस्य शतक चित्रस्य मूलकथा अस्ति अस्माकं राष्ट्रीय स्वयंसेवक संघेन कृतानां सेवाकार्याणां विवरणं। देशभक्तिद्वारा मानवसेवा इति संघेन कृतानां कार्याणां चित्रीकरणम् एते कृतवन्तः सन्ति। सा एव अत्र कथारूपेण चित्रिता च वर्तते। अस्य शतक चित्रस्य मम मूल्याङ्कनम् अस्ति 10 10 एव। सम्पूर्णतया 10 अङ्कान् अपि अहम् अवश्यं ददामि। अतः भवन्तः सर्वे अपि निश्चयेन शतक चित्रं भवतां कुटुम्बसाकं गत्वा पश्यन्तु। सर्वे अपि एतत् चित्रं द्रष्टुं शक्नुवन्ति। अस्य चित्रस्य सर्टिफिकेट् अस्ति U इति, यूनिवर्सल् इति अस्य चित्रस्य सर्टिफिकेट् अस्ति। अतः सर्वे अपि द्रष्टुं शक्नुमः। एवं रीत्या एतद् मिनी ब्लाग् अत्र परिसमाप्यते। अन्य एक मिनी ब्लाग् मध्ये मिलामः। राम राम।